बिहार बंगाल राज्ययोः निर्वाचनतापः प्रवर्धेत अद्य प्रधानमंत्री नरेंद्र मोदी बिहारस्य जमुई इत्यतः राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशिने कुर्यात् प्रचारकार्यम्। पश्चिम बंगालस्य कूचबिहारस्थले तृणमूल कांग्रेस दलं भवेत् लक्ष्ये। मुख्यमन्त्रिपदासीना ममता बनर्जी इत्यसौ अपि प्रचारकर्मार्थं सिद्धा। सीपीआईएम इत्येतेन दलेन उद्घुष्येत निर्वाचनपरं स्वघोषणापत्रम्। भारतीय जनता पार्टी इत्येतत् दलमपि घोषणापत्र समितेः उपवेशनं सम्बद्धं समायोजयेत्। अपरत्र कांग्रेसदलीयाः कार्यकर्तारः 8 कोटि परिवारेभ्यः वितरेयुः विश्वस्तिपत्रम्। संजय निरुपमः कांग्रेसदलात् 6 वर्षेभ्यः जातः निष्कासितः। अनुशासनहीनताम् अथ दलविरोधि स्ववक्तव्यकारणात् जातः तद्विरुद्धः पदक्षेपः। तावत् संजय निरुपमः स्वकीयस्य अग्रिमक्रमस्य कुर्यात् प्रकाशनम्। कर्करोगस्य रोगिभ्यः देशे अद्य प्रभृति समारब्धः स्यात् गृहगतः आनुवंशिकता धृतः चिकित्सा पद्धतिविशेषः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः आईआईटी बॉम्बे इत्यत्र कुर्यात् एतस्य शुभारम्भम्। मद्यनीतिगत प्रवञ्चना प्रकरणे बीआरएस दलीयायाः नेत्र्याः के कविता इत्येतस्याः निगडनमोचनाय दिल्ल्याः राउज़ एवेन्यू इत्याख्ये न्यायालये चर्चा अद्य। एप्रिल मासस्य 9 दिनाङ्कं यावत् अस्ति के कविता न्यायिके निगडने। आईपीएल इत्याख्यायां क्रिकेट प्रतियोगितायां कोलकाता नाइट राइडर्स इत्येतेन दलेन दिल्ली कैपिटल्स इत्येतत् दलं पराजित्य अजस्रं तृतीयः जयः समर्जितः। अद्य अहमदाबादे गुजरात टाइटन्स इत्यस्य स्यात् सामुख्यं पंजाब किंग्स इत्येतत् दलविरुद्धम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य बिहार राज्यस्य जमुई स्थाने नैर्वाचनिकं शङ्खनादं कुर्यात्। जमुई इत्यत्र आयोज्यमानायाम् एतस्यां सभायां बिहार राज्याय राष्ट्रीय जनतांत्रिक संयुतेः निर्वाचन प्रचारयात्राः आरप्स्यन्ते। जमुई इत्यत्र तावत् प्रथमायाम् एतस्यां निर्वाचनसभायां सर्वेषां घटकदलानां शीर्षनेतारः उपस्थास्यन्ति। जमुई लोकसभासने तावत् चिराग पासवान इत्यस्य भगिनी पतेः अरुण भारती इत्यस्य समक्षं राष्ट्रीय जनता दलस्य अर्चना रविदासः निर्वाचनसङ्गरे प्रतिद्वन्द्विनी भविष्यति। चिराग पासवानः प्रधानमन्त्रिणं भृशं प्रशंसन् उक्तवान् यत् लोकजनशक्ति पार्टी इति दलाय अथ जमुईवासिभ्यः गर्वविषयः अस्ति एषः यत् प्रधानमन्त्री एतस्मिन् निर्वाचनक्षेत्रे बिहार निर्वाचनाय स्वीय प्रचाराभियानं कुरुते इति। कांग्रेस दलेन इतोपि 2 लोकसभा प्रत्याशिनोः नाम्नोः उद्घोषणं कृतम्। मथुरा लोकसभा क्षेत्रतः मुकेश धनगरः कांग्रेस दलीयः प्रत्याशी भविष्यति। तत्रैव सीतापुर लोकसभासनतः कांग्रेस दलेन नकुल दुबे इत्यस्य स्थाने राकेश राठौर इत्येषः प्रत्याशित्वेन अस्ति उद्घोषितः। परम् अधुना अपि कांग्रेस दलेन अमेठी रायबरेली लोकसभासनाभ्यां स्वीय प्रत्याशिनोः नामनि नैव स्तः घोषिते। भारतीय जनता पार्टी इत्येतस्य दलस्य अध्यक्षः जेपी नड्डा स्वदलसमर्थने मतदातॄणां सहमतिं प्राप्तुम् अद्य उत्तराखण्ड राज्यं गच्छति। 2 दिनात्मके यात्राप्रसङ्गे सर्वादौ जेपी नड्डा अल्मोड़ा स्थिते पिथौरागढ़स्थले प्रायः 12:30 वादने जनसभामपि सम्बोधयेत्। ततः अनन्तरं च भाजपेति दलस्य अध्यक्षः जेपी नड्डा देहरादून स्थिते विकासनगरे अपि जनसभामेकां समुद्बोधयेत्। उत्तराखण्ड राज्यस्य सर्वेषु अपि 5 लोकसभासनेषु प्रथमचरणात्मकं मतदानम् एप्रिल मासिके 19 दिनाङ्के अनुष्ठास्यते इति अवधातव्यम्। तावत् राज्ये भूयोपि 37,000,383 लक्षसङ्ख्याकाः मतदातारः 55 प्रत्याशिनां राजनीतिकं भाग्यनिर्णयं करिष्यन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य मुम्बई यात्रां कुर्यात्। राष्ट्रपतिः तत्र भारतीय प्रौद्योगिकी संस्थानस्य बॉम्बे परिसरे कर्करोगोपचाराय भारतनिर्मितायाः प्रथमायाः जीन् थेरेपी इत्यस्याः उपचारपद्धतेः शुभारम्भं करिष्यति। एतस्याम् उपचारपद्धत्यां रोगिणः आनुवंशिक्याः अध्ययनं क्रियते। शरीरे च कर्करोगस्य ये अंशाः भवन्ति तेषां
परिवर्तः एतस्मिन् आनुवंशिकता धृते उपचारे क्रियते। एतेन कर्करोगकारणभूतानाम् अंशानां वृद्धिः अत्यन्तं न्यूना भवति। जीन् थेरेपी इत्याख्यः आनुवंशिकता धृतः एष उपचारः विविधमाध्यमैः क्रियते। एषः च उपचारप्रविधिः साक्षात् कर्करोगजनकान् शरीरवर्तिनः अंशान् लक्ष्यीकृत्य कार्यं करोति। लोकसभा निर्वाचनस्य द्वितीयचरणाय नामाङ्कनपत्र प्रपूरणस्य अद्य अन्तिमं दिनमस्ति। एतस्मिन् चरणे मणिपुर लोकसभा क्षेत्रेण सममेव 12 राज्यानां केन्द्रशासितप्रदेशानां 88 लोकसभासनेषु मतदानानि आयोजयिष्यन्ते। तावत् बहिः स्थितस्य मणिपुर निर्वाचनक्षेत्रस्य एकस्मिन् भागे प्रथमचरणे मतदानम् आयोजयिष्यते। तत्रैव केरल, कर्णाटक, राजस्थानोत्तरप्रदेश, महाराष्ट्र, मध्यप्रदेश, असम, बिहार, पश्चिमबंगाल, छत्तीसगढ़ राज्येषु मतदानं भविष्यति। गतदिने ताइवानदेशे प्रचण्डः भूकम्पाघातः समनुभूतं गतः, येन तत्र महती जनधनहानिः सञ्जाता। प्रधानमन्त्री नरेन्द्र मोदी तावत् ताइवानदेशे दुरापन्नं भूकम्पम् अनुशोचितवान्। प्रधानमन्त्री स्वीये सामाजिकसञ्जालपटले एक्स इत्यत्र लिखितवान् यत् ताइवानदेशे भूकम्पकारणेन सञ्जातां जनधनक्षतिं दृष्ट्वा अत्यन्तं दुःखितः अस्मि। शोकाकुलान् परिवारान् प्रति मदीयाः संवेदनाः अथ व्रणितानां शीघ्रस्वस्थतां कामये। दुःखमनुभवद्भिः ताइवानदेशवासिभिः सह एकात्मभावेन वयं स्थिताः स्मः। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधिभूता रुचिरा कम्बोजः अवदत् यत् भारते अपजीयमाना निर्धनता अथ च अन्ताराष्ट्रियस्य श्री अन्न इत्येतदर्थं निर्धारितस्य वर्षस्य नेतृत्वं कुर्वतः भारतस्य प्रगतिः वैश्विकखाद्यसुरक्षां प्रति अस्माकं प्रतिबद्धतां प्रकाशयति। अक्षयपात्रस्य 40 लक्षसंख्याकेभ्यः बालेभ्यः भोजनप्रदानस्य लक्ष्येण प्रेरिताः वयं वसुधैव कुटुम्बकम् इति कथनं परिपालयन्तः स्मः। छत्तीसगढ़ राज्यस्य बीजापुर जनपदस्य कोरचोली अरण्ये मंगलवासरे विहितस्य सैन्यसंघर्षस्य अनन्तरम् एतावता 13 नक्सलवादिनां शवाः प्राप्ताः। ज्ञातमेव यत् छत्तीसगढ़े नक्सलवादिभिः सह जाते संघर्षे सुरक्षाबलैः महती सफलता अर्जिता अस्ति। अत्र तावत् डीआरजी, सीआरपीएफ, कोबरा, बस्तर फाइटर्स, बस्तरिया बटालियन, सीएएफ इत्येतेषां सुरक्षा सैन्यबलानां संयुक्तदलं सम्मिलितम् आसीत्। सुरक्षाकर्मिभिः ततः अनेकानि शस्त्राणि अपि निगृहीतानि, येषु इंसास, एलएमजी, AK-47 प्रभृतीनि स्वचालितानि शस्त्राणि सम्मिलितानि सन्ति। भाजपा इत्यस्य दिल्ल्याः सूचना संचार माध्यम विभागेन दिल्ल्याः आपदलपक्षतः मन्त्रिपदासीनायै आतिशी इत्यस्यै वैधानिकी अधिसूचना प्रेषिता। तदनुसारेण तत्पक्षतः विहितान् आरोपान् आलक्ष्य क्षमां याचितुं निर्दिष्टमस्ति। अन्यथा तस्याः विरुद्धं न्यायालये मानहानिपरः अभियोगः प्रवर्त्येत इति। वस्तुतः आतिशी इत्येतया उक्तमासीत् यत् तत् समीपस्थजनमाध्यमेन तदुपरि दलपरिवर्तनपरः आपीडः प्रवर्धितः अस्ति इति। तया आत्मनः सौरभ भारद्वाजस्य, राघव चड्डा इत्येतस्य, दुर्गेश पाठकस्य च निगडनभीतिः अपि प्रकटिता आसीत्। आपदलीयः नेता गोपालरायः वार्ताहर सम्मेलनं सम्बोधयन् भाजपादलम् अभिलक्ष्य प्रतिपादितवान् यत् केन्द्रप्रशासनं निरङ्कुशतया शासनं निभालयति इति। गोपालरायः तावत् एतदपि घोषितवान् यत् एप्रिल मासस्य 7 दिनाङ्कतः सामूहिकोपवासः आयोज्येत इति। आम आदमी पार्टी इति दलस्य सांसदः संजय सिंहः शीर्षन्यायालयस्य आदेशानुसारं दिल्ली स्थितात् तिहाड़ कारागृहात् विमुक्तः जातः। ध्येयम् एतत् यत् मदिरा नीतिगत भ्रष्टाचार प्रकरणे आरोपी संजय सिंहः गतवर्षतः एव तिहाड़ कारागृहे बन्दीकृतः आसीत्। तावत् कारागृहात् बहिः आगतः संजय सिंहः कारागृहे बन्दीकृतस्य दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य पत्नीं मिलितवान्। सहैव आम आदमी पार्टी इति दलस्य कार्यालये सः कार्यकर्तॄन् अपि सम्बोधितवान्। आप इति दलस्य सांसदस्य संजय सिंहस्य कारागृहात् मुक्तिप्रकरणे भाजपेति दलस्य राष्ट्रीय प्रवक्त्री शाजिया इल्मी इत्येषा उक्तवती यत् संजय सिंहः कारागृहात् बहिः आगतः अस्ति, नैव सः आरोपात् विमुक्तः। तावत् शाजिया इल्मी इतोपि उक्तवती यत् संजय सिंहस्य कारागृहात् बहिः आगमनानन्तरं दलं विरोधं प्रकटयिष्यति इति। उच्चतमन्यायालयेन केषुचित् राज्येषु वित्तगत कुप्रबन्धनस्य विषये बृहत् निर्णयः कृतः अस्ति। कतिपयदिनपूर्वमेव उच्चतमन्यायालयेन केरलराज्याय गतवित्तीयसत्रार्थं प्रायः 11,000 कोटिरूप्यकाणाम्
अतिरिक्त ऋणग्रहणस्य अनुमतिप्रदानक्रमे किमपि सौविध्यं न प्राप्येत इति निर्दिष्टमासीत्। वस्तुतः उच्चतमन्यायालयेन उक्तं यत् केरलराज्यस्य वित्तीय दुरवस्था पुनरपि समयादिवर्धनपरं सौविध्यं प्रापयितुं न कथमपि विचारयोग्या इति। वस्तुतः केरलराज्यपक्षतः 93-200तमस्य अनुच्छेदस्य आधारेण केन्द्रप्रशासनं ऋणप्राप्त्यै पुनरपि सौविध्यप्राप्तिरूपं साहाय्यं कर्तुं शक्नोति इति चर्चितमासीत्। अथ एतद्विरुद्धं केन्द्रप्रशासनपक्षतः उक्तं गतं यत् एवं तर्कः निराधारः इति, यतः अनुच्छेदस्य एतस्य तथा व्याख्यानं न सम्यक्, यतः राज्यविरुद्धं संघशासननियमान् आश्रित्य केन्द्रप्रशासनं विशेषशक्त्यनुगुणं राज्यस्य ऋणजाते अपि समयं समारोपयितुम् अर्हति एव इति। इंडियन प्रीमियर लीग इति प्रतियोगिता श्रृंखलायां गतदिने क्रीडिते द्वन्द्वे कोलकाता नाइट राइडर्स इत्येतेन दलेन दिल्ली कैपिटल्स इति दलं 6,100 धावनाङ्कैः पराभूतम्। इत्थं प्रतियोगिताक्रमे अनुक्रमं तृतीयं जयं प्राप्तवत् कोलकाता नाइट राइडर्स इत्येतत् दलम्। प्रतियोगिताङ्कतालिकायां स्वीयं दलं तावत् शीर्षस्थाने एतत् दलं तावत् आगतमस्ति। तावत् कोलकाता नाइट राइडर्स दलस्य अग्रिमा स्पर्धा चेन्नई सुपर किंग्स इति दलविरुद्धम् एप्रिल मासस्य 8 दिनाङ्के भविष्यति। इंडियन प्रीमियर लीग इति प्रतियोगिता श्रृंखलायाम् अद्यतनी स्पर्धा अहमदाबादे खेलिष्यते, यत्र गुजरात टाइटन्स इत्येतत् दलस्य सामुख्यं पंजाब किंग्स इति दलेन समं भवेत्। अवधेयास्पदमेतत् यत् प्रतियोगिताक्रमे गुजरात टाइटन्स इति दलेन साम्प्रतं यावत् स्पर्धात्रयं खेलितं, तत्र स्पर्धाद्वये दलेन जयः प्राप्तः अस्ति। तत्रैव पंजाब किंग्स इत्येतेन दलेन अपि एतस्यां प्रतियोगितायां स्पर्धात्रयं खेलितं, यत्र एकस्मिन्नेव द्वन्द्वे तेन जयः अर्जितः अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।